अहम प्रतापचंद्र षडंगी लोकसभायाः सदस्यत्वेन निर्वाचितः। अहं संस्कृतेन वक्तुमिच्छामि। अनुमति मिलिष्यति वा? संस्कृत अस्माकं राष्ट्रस्य प्राण भवति। संस्कृतं विना भारतस्य कल्पनामपि असम्भवं। मानवीय मूल्यबोधानां भण्डार भवति अस्माकं संस्कृत साहित्य। साधारण जीवन समुन्नत विचार संपन्नः सामान्य स्थलात् संसद यावत् सदैव संस्कृताय संस्कृतोत्कर्षाय च सेवाव्रती संस्कृत समुपासकः विचक्षणः हि अस्ति लोकसभायाः प्रसिद्धः सांसदः प्रतापचन्द्रः षडंगी, यस्य सकलमपि जीवनं संस्कृतेन अस्ति ओतप्रोतम्। संस्कृत विषये प्रतापचन्द्र षडंगी वर्यः किं विशिष्टं चिन्तयति इति जानीमः वार्तावल्याः एतस्मिन् अभिनवे साक्षात्कारक्रमे। नमस्कारः महोदय। नमस्कार। वार्तावली कार्यक्रमस्य विशिष्टे संवादक्रमे एतस्मिन् भवतः हार्दिकं स्वागतं करोमि। महोदय, संस्कृतज्ञः सांसदः भवान्, संस्कृतेन संसदः भवान् सम्भाषणमपि करोति, एतस्मिन् विषये किं चिन्तयति? नहीं, अहं वास्तवे संस्कृतज्ञ न अस्मि। संस्कृतं प्रति मम मनसि श्रद्धा अस्ति। अहं स्वचेष्टया यदा कुत्रापि संस्कृतकार्यक्रमे गच्छामि संस्कृतेन वक्तुं प्रयासं करोमि। संसदे अपि अहं संस्कृतेन वदामि। संस्कृतं मम श्रद्धाया विषय होती। अहम वास्तविकतया संस्कृत मातुः सेवकः इति चेत् वास्तविक संस्कृत भाषा एक अंतः प्रेरणा युक्त भाषा। संस्कृत भाषा एक कृत्रिम भाषा न भवति, एक प्राकृतिक भाषा, स्वयंभू भाषा। यतः भगवान श्रीकृष्णेन श्रीमद्भगवद्गीताया उक्तं यदि यदा चरति सृष्टं तत्तद्देवेतरो जनः स यत् प्रमाणं कुरुते लोकास्तदनुवर्तते। संस्कृत एक देव भाषा, गीर्वाणवाणी, अमृत भाषा। यदा कदापि अवसरं मिलति अहं संस्कृतेन वक्तुं प्रयासं करोमि। तद् दृष्ट्वा जनाः चिन्तयन्ति सम्भवतः ये प्रताप षडंगी संस्कृत उपाधि न प्राप्तवान्, परन्तु प्रयासं कृत्वा संस्कृतेन वक्तुं पारयति। तर्हि वयं सर्वे किमर्थं न पारयामः? अत्यंत उत्कृष्ट रूपेण, उत्कृष्टतर रूपेण अहं संस्कृतं, वयं सर्वे संस्कृतं वक्तुं पारयामः। आत्मविश्वासस्य वर्धनं भवति। महोदय, तत्र संसदि भाषान्तरकार्यं, सांसदानां भाषणानां तत्र वक्तव्यानां भाषान्तरकार्यमपि प्रचलति। तत्र संस्कृति अपि, संस्कृतस्य अपि भाषान्तरकार्यं संस्कृतभाषायाम् अपि भवति। एतस्मिन् विषये मया एतदपि श्रुतं यत् भाषान्तरकार्याणाम्, अनुवादकार्याणां तत्र प्रकाशनमपि शीघ्रमेव भविष्यति। एतस्मिन् विषये भवान् किं चिन्तयति? कः विचारः भवतः? तत्तु अतीव उचितं। यथा समस्तभाषाणां प्रकाशनं भवति तर्हि संस्कृतभाषाणाम् अपि प्रकाशनं भवतु। तन्माध्यमेन जनाः अपि समीचीनरूपेण ज्ञातुं पारयति। किं किं संस्कृतेन सांसदाः वदन्ति ते अपि ज्ञातुं पारयन्ति। महोदय, मम अग्रिमः प्रश्नः अस्ति यत् शिक्षानीतौ, राष्ट्रियशिक्षानीतौ तत्र भारतीयज्ञानपरम्परायाः पाठ्यक्रमः तत्र प्रचलति। युवानः पठन्ति, छात्राः पठन्ति। एतस्य कथं प्रभावं पश्यति भवान् भविष्ये? अवश्यं प्रभावः अत्यन्त प्रेरणादायकः भविष्यति। माननीय नरेंद्र मोदी महोदयेन शिक्षानीतौ अत्यन्त प्रेरणादायक परिवर्तनं कृतवन्तः। अस्माकं ज्ञानपरम्परा अत्यन्त प्राचीना। अतीतस्य घनान्धकार वेदने इतिहासत दूरं दन्तकथया तीक्ष्णधारमपि असमर्थ। तस्मिन् समये अस्माकं देशे एक चमत्कार सभ्यता संपन्न सुसंस्कृत राष्ट्रजीवनस्य प्रारम्भः अभवत्। अस्माकं ऋषयः सगर्वेण कथितवन्तः क्रयन्तु विश्वमार्यम्, अर्थात् समग्र विश्वे वयं ज्ञानालोक वितरणं करिष्यामः, वयं तेषां स्पर्धितोत्तरदायात्। तस्मिन् समये अपि कला, साहित्य, विज्ञान, दर्शन, गणित, खगोल विद्या, ज्योतिर्विद्या, चिकित्सा विद्या, वास्तुशास्त्र, युद्ध विद्या, अर्थशास्त्र, राजनीतिशास्त्र, अध्यात्मशास्त्र, समग्र ज्ञान विज्ञानस्य भण्डार अस्माकं संस्कृत वाङ्मये स्थितमासीत्, अद्यापि अस्ति। इदानीमपि समग्र विश्वस्य ज्ञानकेन्द्र भवति भारतः। वास्तविकतया समग्र विश्वस्य श्रद्धा इदानीं भारतं प्रति समाकृष्टा भवति। तद्भवति अस्माकं संस्कृत साहित्य कारणतः। संस्कृत साहित्ये किं मानव आसीत्? विज्ञानम् अस्ति, दर्शनम् अस्ति, सर्वमेव अस्ति। अतः अस्माकं ज्ञान परंपरा एक होलिस्टिक एजुकेशन, सामग्रिक शिक्षा प्रदानार्थं प्रेरणा ददाति। अस्माकम् उपनिषदे एक चमत्कार उपाख्यानम् अस्ति। एक अत्यंत
तेजस्वी ब्रह्मचारी गुरुदेवानां कृते कथितवन्तः कस्मिन् भगवो विज्ञाते सर्वमिदं विज्ञातं भवति इति. What is that by knowing which we can know the whole universe? Is there any common principle? गुरुदेव अत्यंत चमत्कार तात्पर्यपूर्ण उत्तर प्रदाति. स कथयति द्वे विद्ये वेदितव्ये इतिहासम् अपरा अपराश्च. सत्यं. द्वे विद्ये इति अपरा विद्या ऑर्डिनरी साइंस इतिहास भूगोल दर्शन सर्वमेव अपरा विद्या. वेदाः अपि अपरा विद्या ऋषयः कथयन्ति साहसपूर्वकम्. त्रिपरा विद्या किम्? अतः परा तया यत् अक्षरम् अधिगम्यते ऋषयः कथयन्ति. वो अनंत ईश्वरस्य प्रत्यक्ष ज्ञानं कारयति तद्भवति परा विद्या श्रेष्ठ विद्या. तथा अस्माकं समग्र उपनिषत् साहित्ये ईदृशी आत्मज्ञानं पूर्णमस्ति. अर्थात केवल आध्यात्मिक उन्नति न कथितवन्तः भवति उन्नति उभयविधं. सत्यं. तत् सामग्रिकशिक्षा अस्माकं ज्ञानपरम्परा. अस्तु महोदय, तर्हि विकसितभारतस्य संकल्पना अस्ति. तत्र संस्कृतस्य कथं स्थानं पश्यति भवान् यदा राष्ट्रियशिक्षानीतौ अपि भारतस्य ग्रन्थानां तत्र अध्ययनाध्यापनं प्रचलति? महाभारते एक उपाख्यानम् अस्ति. कदाचित् पितामह भीष्म महोदयानां कृते एक प्रश्नम् आगच्छति विकसितराष्ट्रस्य लक्षणं किम्? स कदापि स्विमिङ्ग् पूल् रास्ता मार्ग इत्यादि न कथितवान्. स कथयति यदा घनान्धकारे रात्रस्य घनान्धकारे एक सुन्दरी तरुणी दिव्याभरणभूषिता दिव्यालङ्कार विमण्डितां भूत्वा ग्राम नगर पहाड़ पर्वत अरण्य सर्वत्र निर्विघ्नेन विचरणं कर्तुं पारयति तद्भवति विकसितराष्ट्रस्य लक्षणं. कथं? अस्य राष्ट्रस्य चरित्र व्यक्तिचरित्र अत्यन्त समुन्नत भवति अन्यथा ईदृशी सम्भावना नास्ति. अस्माकं परम्परायां शिक्षायां चरित्रघटनोपरि सर्वाधिक गुरुत्वम् अस्ति. मनु महाराजेन सहस्र वर्षात् पूर्वम् उक्तवान् एतद् देशप्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवः. अस्माकं संस्कृतवाङ्मये समग्र मूल्यबोधानां भण्डारम् अस्ति. मातृभक्ति पितृभक्ति गुरुभक्ति देशभक्ति गौभक्ति समाजनिष्ठा जननी जन्मभूमिश्च स्वर्गादपि गरीयसी. अतः संस्कृत वाङ्मय विषये संस्कृत ज्ञानं भविष्यति. ईदृशी मूल्यबोधानां प्रयोग माध्यमेन युवावर्गाणां चरित्र निर्माणं भविष्यति. यस्मिन् राष्ट्रस्य चरित्र युवावर्गाणां चरित्र उन्नतं भविष्यति तस्मिन् राष्ट्रस्य भविष्यतमपि समुज्ज्वल भविष्यति. शिक्षाया उद्देश्य किं? सा विद्याया विमुक्तये. अस्माकं वेदाः कथयन्ति विद्या द्वारा मनुष्य दरिद्रतातः मुक्ति प्राप्स्यति अज्ञानतातः मुक्ति प्राप्स्यति दुर्बलतातः मुक्ति प्राप्स्यति अपूर्णतातः मुक्ति प्राप्स्यति पुनः जन्म मरण चक्रतः अपि मुक्ति प्राप्स्यति. अतः राष्ट्रजीवन समुन्नत भविष्यति. किन्तु राष्ट्र भवति व्यक्तीनां समाहारः. यदि व्यक्तिजीवन समुन्नत भविष्यति ज्ञान विज्ञानस्य प्रभावेन तर्हि राष्ट्रभक्त चरित्रवान् अन्यायस्य प्रतिकार कर्तुं समर्थ ईदृशी बलविक्रमभरा युवा वर्गाणां माध्यमेन राष्ट्रजीवने अपि परिवर्तनं भविष्यति रूपान्तरणं भविष्यति. सत्यं महोदय. एकवाक्येन किं भारतं किं संस्कृतम् इति यदि भवान् वक्तुम् इच्छति युवभ्यः तर्हि अत्र किं प्रकाशयिष्यति भवान्? भारतीय संस्कृति संस्कृताश्रयी. भगवान् व्यासदेवेन इति पूर्वं गुरु परंपरा क्रमेण श्रुत्वा लक्ष वेद श्लोका वेदमन्त्रः अस्माकं पूर्वजाः मनसि धारितवन्तः. कालक्रमेण जनानां स्मृतिशक्ति ह्रासकारणतः वेदज्ञानं विलुप्तं भविष्यति इति विचिन्त्य व्यासेन तेषां संकलनं कृतवन्तः देवनागरी लिपि माध्यमेन. पुनः वेदानाम् आपातविरोधी मतवादानां सामञ्जस्य विधाय ते एक अद्भुत तर्कपूर्ण शास्त्रं रचितवन्तः यद् भवति व्याससूत्र अथवा ब्रह्मसूत्र अथवा शारीरिकसूत्र अथवा वेदांत सूत्र. पुनः अष्टादश पुराणानि रचितवन्तः. पुनः श्रीमद्भागवत अद्वितीय भक्ति ग्रंथ रचितवन्तः. श्रीमद्महाभारत लक्ष्य श्लोकात्मक समस्त विद्यानां भण्डार ते रचितवन्तः. तन्मध्ये दीपस्तंभ स्वरूप दर्शन शास्त्र शिरोमणि श्रीमद्भगवद्गीता अपि संयोजितवन्तः. पंचदशी भवतु विवेक चूड़ामणि भवतु समस्त शास्त्र संस्कृतेन युक्तं. किं सर्वाणि शस्त्राणि परित्यज्य वयं भारतस्य कल्पना कर्तुं पारयामः वा? नहि. जनाः कथितवन्तः विना रामायणं गीतां विना कविं कालिदासं भारतं भारतमनेः. अतः संस्कृतं त्यक्त्वा भारतस्य कल्पना कर्तुं न.
परन्तु युवानः जानन्तु यत् संस्कृते सकलविधमपि शास्त्रं तत्र ते सर्वमपि ज्ञातुं शक्नुवन्ति अवश्यम्। इति एतस्मिन् विषये। अस्तु महोदय, तर्हि संस्कृतं विना भारतं नैव। भारतस्य ज्ञानार्थं गौरवान्वितं ते युवानः भवन्तु, भविष्यमपि गौरवान्वितं स्यात्। संस्कृतं पठित्वा संस्कृतम् अधीत्य। वार्तावली कार्यक्रमाय भवता समयः प्रदत्तः, धन्यवादः। नमस्कारः। सुसंस्कृतं